महाधन्वा दृढव्रती त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा वृक्षम् आरुह्य शाखायां लम्बमानं शवं स्कन्धे आरोप्य अधः आगतवान्। ततः यथा पूर्वं मौनेन श्मशानाभिमुखं प्रस्थितवान् च। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, लोके कापि व्यक्तिः सर्वेषु विषयेषु परिपूर्णा न इत्येषः विषयः देशाधिपतिना भवता ज्ञातः स्यात् एव। अतः एव राजानः न केवलं मन्त्रालोचनार्थम् अपि तु राजनीतेः विषये इतरेषु ऐहिकामुष्मिकविषयेषु चापि मार्गदर्शनं प्राप्तुं मन्त्रिणां नियुक्तिं कुर्वन्ति। परन्तु मन्त्रिणः स्वबुद्धिशक्तिं स्वानुभवं ग्रन्थात् प्राप्तं ज्ञानं च मेलयन्तः परस्परविरुद्धाभिप्रायान् यच्छन्ति कदाचित्। तादृशेषु अवसरेषु प्राप्ताः अभिप्रायाः तर्कसम्मताः वा न वा इति ज्ञातुं सूक्ष्मनिर्णयकौशलं सम्पादनीयं भवति राज्ञा। पूर्वं राज्ञा महाधन्वना आरम्भे कष्टम् अनन्तरं च सुखम् अनुभूतम् आसीत्। तस्य कारणं मन्त्री एकं कारणं वदति स्म, गुरु अन्यत् एव कारणं वदति स्म। तादृशः कश्चित् भवतः आस्थानिकः सन् भवतः प्रकृतकष्टस्य कारणीभूतः स्यात् इति भावयामि अहम्। महाधन्वना कीदृशं कष्टम् अनुभूतम् इति ज्ञापयितुं तदीयां कथां श्रावयामि, श्रद्धया शृणोतु तावत् इति। ततः वेतालेन कथा आरब्धा। पूर्वं निषधदेशं महाधन्वा नाम राजा पालयति स्म। सः कदाचित् निश्चितवान् यत् मन्नाम अन्वर्थकं कर्तुं मया एकं महाधनुः प्राप्तव्यम् एव इति। अतः सः मन्त्रिणम् आहूय महाधन्वा इत्यस्य पदस्य अर्थः महाधनुषायुक्तः इति खलु। एतस्मिन् लोके अन्येषु राजसु अविद्यमानां महद्धनुः मम समीपे भवेत्। अतः भवान् अनुक्षणं सर्वान् धनुर्निर्माणप्रवीणान् आह्वयतु। अर्जुनस्य गाण्डीवम् इव रामस्य कोदण्डम् इव मम धनुः अपि प्रसिद्धिं प्राप्नुयात् इति उक्तवान्। राजा एव यदि इच्छति तर्हि असाध्यं किम्? महामन्त्रिशयस्य आह्वानानुगुणं धनुर्निर्माणकुशलाः सर्वे कलाविदः राजधानीम् आगतवन्तः। ते कठिनी, कर्णिका, शङ्खः, स्कन्धः, पल्लवं, हस्तकम् इत्येतैः षड्भिः भागैः सहितं कुशलकार्ययुक्तं धनुः शास्त्रानुसारं निर्मितवन्तः। तद्धनुः दृष्ट्वा एतत् अर्जुनस्य गाण्डीववत् भारयुक्तम् अस्ति। एतादृशं धनुः अन्येषां महाराजानां समीपे नास्ति इति वदन्तः सर्वे श्लाघितवन्तः। एकस्मिन् शुभमुहूर्ते महाधन्वा तत् धनुः उन्नीय ज्याबन्धनं कृत्वा स्कन्धे धरन् सर्वेषाम् अभिनन्दनपात्रतां गतः। एकस्मिन् दिने महाधन्वा तद्धनुः धृत्वा मृगयार्थं वनं गतवान्। तस्मिन् समये क्वचित् वृक्षेण धनुषः घट्टनम् अभवत्। तेन धनुषि लघुविभेदः दृष्टः। राजा प्रासादं प्रति गत्य कुशलकर्मकराणां द्वारा धनुः सम्यक् कारितवान्। अनन्तरदिने सः एतां घटनां स्वधनुर्विद्यागुरुम् उक्तवान्। सः गुरुः दीर्घशलाकया तस्य धनुषः औन्नत्यस्य मापनं कृतवान्। अनन्तरम् एकस्मिन् वृत्ते पद्मं लिखित्वा दीर्घशलाकायाः समानकारकान् लघुखण्डान् कृत्वा तान् शिलाखण्डान् पद्मस्य दलानाम् उपरि स्थापयित्वा
किञ्चित् कालं यावत् चिन्तामग्नः सन् उपविष्टवान्। अनन्तरं सः राजानम् उक्तवान्, एतत् सूक्ष्मरीत्या परिशीलयतु भवान्। एतेषु पद्मदलेषु वृत्तद्वयम् अस्ति। एतत् पद्मचक्रम् इति उच्यते। शलाकाखण्डाः वृत्तद्वयेन युक्तानि दलानि च यदि दीर्घेण समत्वं प्राप्नुवन्ति तर्हि धनुः दोषमुक्तम् इति वदति पद्मचक्रस्य आधारभूतं धनुःशास्त्रम्। एतस्मिन् शास्त्रे मम गुरुः अजेयः यावत् जानाति ततोऽपि अधिकम् अन्यः कोऽपि न जानाति। एते शलाकाखण्डाः पद्मदलदैर्घ्येन समानाः न सन्ति। एतेन ज्ञायते यत् धनुः औष्मिकनामकेन दोषेण पीडितम् अस्ति इति। अतः एतस्य धरणेन भवान् बहु कष्टम् अनुभविष्यति इति। गुरुणा उच्चं युक्तम् इति राजा यद्यपि ज्ञातवान् तथापि धनुषि स्थितां प्रीतिं निग्रहीतुम् अशक्नुवन् सः तस्य धरणं न त्यक्तवान् एव। अनन्तरं केषुचित् एव दिनेषु एतस्य राज्यस्य उपरि शत्रुराजः आक्रमणं कृतवान्। तस्मिन् अवसरे दोषयुक्तं एतद्धनुः धृत्वा महाधन्वा युद्धं कृत्वा पराजयं प्राप्तवान्। कारागृहे अवमानम् अनुभवितुम् अनिच्छन् राजा युद्धभूमिं परित्यज्य अश्वम् आरुह्य पार्श्वस्थम् अरण्यं प्रविष्टवान्। सः अरण्ये बहु दूरं गत्वा शान्तिम् अनुभवन् कस्यचित् वृक्षस्य अधः उपविश्य चिन्ताक्रान्तः जातः। तस्मिन् समये वनस्य जनाः तं दृष्ट्वा धावन्तः गत्वा स्वामिनम् एतं विषयम् उक्तवन्तः। वनजनानां नायकः राजसमीपम् आगत्य, महाराज, भवतः राज्यं शत्रुजनैः आक्रान्तम् इति श्रुतम्। भवान् किञ्चित् कालं यावत् समाधानेन भवतु। यदा कोलाहलः न्यूनः भविष्यति तदा अस्माकं जनानां साहाय्यं स्वीकृत्य आक्रमणं कृत्वा पुनः राज्यं प्राप्तुं शक्यते इति उक्तवान्। तस्मिन् प्रदेशे विद्यमानाः सर्वे वनजनाः धनुः गृहीत्वा एव अटन्ति स्म। महिलाः अपि धनुः गृहीत्वा एव अटन्ति इति एषः विषयः तु राज्ञः बहु सन्तोषाय जातः। सः वनजनानां नायकम् उद्दिश्य, भवतां धनुः बहु लघु, मम धनुः तु महाकारकम्। तस्य उन्नयनम् अपि क्लेशकरम्। किमर्थम् एवम् इति पृष्टवान्। तदा सः वनवासिजननायकः विनयेन, महाराज, भवान् सर्वं जानाति एव। सर्वस्य अपि शास्त्रसम्मतं यत्किञ्चित् कारणं भवति एव। अस्माकं जीवनपद्धतिः यदा परिशील्यते तदा ज्ञायते यत् अस्मादीयं धनुः लघु भवेत् इति। कस्यचित् रथस्य उपरि, अश्वस्य उपरि, गजस्य उपरि वा उपविश्य युद्धं कर्तुम् आनुकूल्यं कल्पयन्ति भवतां धनूषि। तादृशानि अस्माकं प्रयोजनाय न भवन्ति। तादृशानि धनूंषि वयम् आत्मरक्षणार्थं युद्धेषु क्वचित् उपयुञ्ज्महे। अस्माकं धनूंषि यद्यपि लघूनि तथापि तानि शास्त्रोक्तरीत्या एव निर्मितानि सन्ति। तेषु कोऽपि दोषः दृश्यते चेत् तत् वयं क्षिपामः इति उक्तवान्। धनुषि औष्मिकनामकः दोषः किञ्चित् अस्ति इति गुरुणा उक्तं वचनं तदा महाधन्वा स्मृतवान्। तस्य दोषस्य प्रभावतः राजा मुक्तः न आसीत्। अतः सप्ताहाभ्यन्तरे एव पुनरपि शत्रुराजः वनजनानाम् उपरि अपि आक्रमणं कृतवान्। वनजनानां पराक्रमे, युद्धकौशले च विश्वासहीनः महाधन्वा
स्वस्य दुरदृष्टं निन्दन् ततः धावन् पार्श्वग्रामस्य कस्यचित् पुरातनदेवालयस्य अन्तः प्रविष्टवान्। अल्पे एव समये महाधन्वा बुभुक्षया पीडितः जातः। तां पीडां सोढुम् अशक्नुवन् सः देवालयस्य मण्डपस्य उपरि भागे डयमानान् पारावतान् ग्रहीतुं जालरूपेण स्वस्य उत्तरीयं प्रसारितवान्। परन्तु तदा विचित्रम् एकं प्रवृत्तम्। पूर्वं निषधराजस्य नलस्य कथायां यथा प्रवृत्तं तथैव अत्र अपि प्रवृत्तम्। तन्नाम पारावताः तस्य उत्तरीयं गृहीत्वा एव उड्डीय गतवन्तः। तद्दृष्ट्वा महाधन्वा नितरां कुपितः जातः। महता कोपेन एतस्य धनुषः कारणात् एव कष्टानि आगतानि इति चिन्तयन् सः आत्मना किं क्रियमाणम् अस्ति इति अजानन् एव पुरतः स्थितं शिलाखण्डं लक्ष्यीकृत्य बलात् एकं बाणं प्रयुक्तवान्। न केवलं तावत् तद्धनुः अपि खण्डयित्वा क्षिप्तवान्। अनन्तरं महाधन्वा शिलाखण्डस्य समीपं गतवान्। तत्र सः शतधा भग्नं शिलाखण्डं दृष्टवान्। शिलाखण्डस्य अधोभागे काचित् गुहा तेन लक्षिता। गुहायाः अन्तः पेटिकासु अमूल्यानि रत्नानि, वज्राणि, सुवर्णनाणकानि च तेन दृष्टानि। राजा तानि महता आश्चर्येण आनन्देन च पश्यन् स्थितवान्। तावता वननायकः राज्ञः मार्गम् एव अनुसृत्य आगत्य राजानं दृष्ट्वा नमस्कृत्य, महाराज, भवतः शत्रुराजः अस्माकं धैर्यं, साहसं, युद्धकौशलं च अत्यल्पं भावितवान् आसीत्। वने शिलामयेषु वृक्षबहुलेषु च स्थलेषु अश्वसैन्यं प्रयोजनाय न भवति। नागरिकाः सैनिकाः अपि एतादृशेषु स्थलेषु सम्यक् युद्धं कर्तुं न अर्हन्ति। एतस्मिन् वने एव जननं प्राप्य अत्रैव वर्धितः अस्मदीयः एकैकः अपि भटः दशसैनिकसमानः अस्ति। अतः एव सः राजा अस्माकं बन्दी जातः इति उक्तवान्। महाधन्वा तं वननायकं बहुधा प्रशंसितवान्। ततः गुहायां विद्यमानानि सर्वाणि अमूल्यवस्तूनि वनजनानां साहाय्येन बहिः आनाय राजधानीं प्रति नीतवान्। यावत् राजा प्रासादस्य समीपं गतवान् तावता तत्र मन्त्री राजगुरुश्च उपस्थितौ आस्ताम्। महाधन्वना आनीतं धनं दृष्ट्वा मन्त्री आश्चर्यम् अनुभवन् राज्ञः मुखात् एव प्रवृत्तं सर्वं ज्ञातवान्। ततः सः राजानम् उक्तवान्, प्रभो, भवतः पूर्वजेषु धनञ्जयः नाम राजा बहून् यज्ञान् कृत्वा दरिद्राणां कृते बहुधा दानं कृत्वा अवशिष्टां सम्पत्तिं तत्रैव गुहायां रहस्यरूपेण संस्थाप्य तस्य उपरि कञ्चित् शिलाखण्डम् आरोप्य वानप्रस्थाश्रमं श्रितवान् इति काचित् किंवदन्ती बहोः कालतः श्रूयते। तेन रहसि स्थापितां सम्पत्तिं प्राप्तुं बहुजनैः बहुधा प्रयत्नाः कृताः। तथापि केनापि तत् स्थलं न ज्ञातम् एव आसीत्। गच्छता कालेन सः विषयः एव जनानां स्मृतिपथात् अपगतः जातः। एषः विषयः अस्माकं प्रपितामह पितामह तातद्वारा अस्माभिः ज्ञातः अस्ति। सः निधिः एव एषः इति मम विश्वासः। भवान् निश्चयेन महाधन्वा एव। धनुषः कारणात् एव निधिः प्राप्तः इति। एतत् श्रुत्वा हसन् राजगुरुः महाराजः यदा औष्मिकदोषेण पीडितं तद्धनुः क्षिप्तवान्
तदनन्तरम् एव तत्सम्बन्धः दोषः निर्गतः, सम्पत्तिः राज्यं च तेन प्राप्तम् इति उक्तवान्। वेतालः एतां कथाम् उक्त्वा, राजन्, महाधन्वनः मन्त्री गुरुश्चापि बुद्धिमन्तौ इत्यत्र नास्ति संशयः। मन्त्रिणः अभिप्रायानुसारं महाधन्वनः धनुषः कारणात् एव तस्य पूर्वजैः रक्षिता रहस्यस्थलस्था सम्पत्तिः दृष्टिगोचरतां गता। तथा च गुरोः अभिप्रायानुसारम् औष्मिकदोषयुक्तस्य धनुषः त्यागानन्तरम् एव गुहा दृष्टा। तयोः मन्त्रिगुर्वोः अभिप्राययोः कतरः अभिप्रायः युक्तः इति विषयः संशयास्पदं जातः अस्ति। एतस्य सन्देहस्य परिहारं जानन् अपि यदि भवान् न वदति तर्हि भवतः शिरः सहस्रधा भग्नं भविष्यति इति उक्तवान्। तदा त्रिविक्रमः, दोषकालपरिस्थितिप्रभावः एव मनुष्यस्य उच्चनीचस्तरस्य कारणम् अस्ति। एतं विषयं लौकिकविषयादिषु ये सूक्ष्मपरिशीलनदृष्टियुक्ताः भवन्ति ते केवलं ज्ञातुं शक्नुवन्ति। अत्र मन्त्री लौकिकः, गुरुः नीतिज्ञः च अस्ति। स्वगुरुणा अजेयेन उपदिष्टानि शास्त्राणि देशकालातीतानि त्रैकालिकानि च इति विश्वासं प्राप्तवान् अस्ति गुरुः। महाधन्वा यदा बाणेन महान्तं शिलाखण्डं ताडितवान् तदा एव गुहा दृष्टिगोचरतां गता। अनन्तरं सः तद्धनुः अपि क्षिप्तवान्। एतेन ज्ञायते यत् गुरुणा औष्मिकदोषयुक्तत्वेन यद् धनुः निर्दिष्टम् आसीत् तस्य कारणात् एव सम्पत्तिः न प्राप्ता इति। एतं सूक्ष्मविचारं मन्त्री ज्ञातवान्, परन्तु शास्त्रज्ञः गुरुः एतद् ज्ञातुं सर्वथा न शक्तः। अतः निश्चयेन वयं वक्तुं शक्नुमः यत् मन्त्रिणः अभिप्रायः एव वस्तुतः तर्कसम्मतः अस्ति इति उक्तवान्। एवं वदता राज्ञा मौनस्य भङ्गः कृतः आसीत् इत्यतः वेतालः शवेन सह अदृश्यः भूत्वा पुनः वृक्षारोहणं कृतवान्।